अथो श्रीमद्भवपुराण परमहंस संहितायां वैयासिक्या नवमस्कंदे प्रथमोध्याय प्रारंभ। श्रीमद्भगवजी महापुराण की जय हो। श्रीमद्भगवजी महापुराण परमहंस संहितायां वैयासिक्या नवमस्कंदे प्रथमोध्याय प्रारंभ। श्रीराजुवाच मन्नंतराणि सर्वाणि तयोक्तानि श्रुतानि मे। श्रीराजुवाच मन्नंतराणि सर्वाणि तयोक्तानि श्रुतानि मे। बीर्याणि अनंत बीर्यस्य हरेस्तस्य कृतानि च जो असौ सत्त्वव्रतनामो राजर्षिर्दवीरेश्वरः ज्ञानं जो अतीतकल्पान्ते लेभे पुरुषो सेवया स वै वैवस्वतः पुत्रो मनोरासीद् इति सुश्रुम। तत्तो तस्यो सुता प्रोक्ता इक्षाकु प्रमुखा नृपः तेषां वंशं पृथक् ब्रह्मन् वंशानुचरितानि च कीर्तयस्व महाभागो नित्यं शुश्रूषताहिनः। जे भूता जे भविष्य भविष्याश्च भवन्ति आद्योतनाश्च जे तेषां न पुण्यकीर्तीनां सर्वेषां वद विक्रमं। जे भूता जे भविष्याश्च भवन्ति आद्योतनाश्च जे तेषां न पुण्यकीर्तीनां सर्वेषां वद विक्रमान्। श्री सुत उवाच एवं परीक्षित राजा सदसि ब्रह्मवादिनं पृष्ठः प्रवाचो भगवान् शुकः परमो धर्मवित्। श्री सुकवाच श्रूयतां मनवो वंशः प्राचुर्येन परन्तप न शक्यते विस्तरतो वक्तुं वर्षो शतैरपि। परावरीशां भूतात्मा परावरीशां भूतानां आत्मा य पुरुषः परः स एवासीद् इदं विश्वं कल्प्यान्ते अन्नं किंचन न किंचन। परावरीशां भूतानां आत्मा य पुरुषः परः परावरीशां भूतानां आत्मा यः पुरुषः परः स एवासीद् इदं विश्वं कल्पान्ते अन्यत् न किञ्चन। तस्यो नभेः समोऽभवत् पद्मकोशो हिरण्मयः तस्मिन् यज्ञे महाराजो स्वयंभूश्चतुरानन मरीचिर्मनसस्तस्य यज्ञे त्वस्वापि कश्यपः दक्षायण्यां ततो अदित्वं विवस्वान् अभवत् सुतः। ततो मनुः श्राद्धदेवः संज्ञायामासो भारत श्रद्धायां जनयामासो शतो पुत्रान् स आत्मवान् इक्षाकुर्मृगोसरयाति दिष्टो धृष्टो करुषकानो नरिष्यन्तं पिषध्वंश नवगंच कविं विभुः। इक्षाकुर्मृगो सरयाति दिष्टो धृष्टो करुषकानो नरिष्यन्तं पिषध्वंश नवगंच कविं विभुः। अप्रजस्व मनः पूर्वं वसिष्ठ भगवान् कीलो मित्रावारुणयोरिष्ट्रिं पूजार्थम् अकरत् विभुः। तत्रो श्रद्धा मनः पत्नी होतारं समयाचत दुहित्रम् अर्थमुपाज्ञं प्रणिपत्तोपयोव्रता। तत्रो श्रद्धा मनः पत्नी होतारं समयाचत दुहित्रार्थम् उपागम्य प्रणिपत्तोपयोव्रता। तत्रो श्रद्ध्याम मनः पत्नी होतारं समयाचत दुहित्रार्थम् उपागम्य
प्रणिपत्तो पयो व्रता प्रेषितो अर्धुर्या प्रेषितो अर्धुरिना होता व्याचरत तत्समाहितः गृहीते होविषी वाचा भषट भषटकारं गृणन्ति जः होतु हुस्तत् व्यभिचारेण कन्नेला नाम सामभवत् होतु होतु हुस्तत् व्यभिचारेण कन्नेला नाम सा अभवत् तं विलक्ष मनुः प्राहु नाति तुष्टो मना गुरुम् भगवन् किमिदं जातं कर्मो वा ब्रह्मवादिनं विपर्ययम् अहो कष्टं मैवं सद्ब्रह्मो विक्रिया जुयं ब्रह्मो वीदो युक्तास्तपसा दग्धकिल्विषः कुतः संकल्पो वैषम्यम् अनृतं विबुधेषु इव निशम्य तद्वचस्तस्य भगवान् प्रपितामह होतोर्व्यतिक्रमं ज्ञात्वा बभासे अरिनन्दनम् एतत्सङ्कल्पवैषम्यं होतुस्ते व्यभिचारतः तथापि साधयिष्येते सुप्रजहस्त्वं सतेजसा एवं व्यवोषितो राजन् भगवान् स महायसा अस्तौषिद् आदि पुरुषम् इलायः पुंस्तकामया तस्मै कामवरं तुष्टो भगवान् हरिरीश्वरः ददौ इला अभवत् तेन शुद्धुन्नः पुरुषर्षभ स एकदा महाराजो विचरन् मृगयाम्बने व्रीतः कतिपयामात्वैरश्रो मारुज्यो सैन्धवम् प्रगृह्य रुचिरं चापं सरांश्च परमाद्भुतानो दंशितो अनुमृगं वीरजगामो दिशमुत्तरं सुकुमारो वरं मेरो रथस्तात् प्रविवेशोः यत्रास्ते भगवान् सर्वे रममानः सहो मया तस्मिन् प्रविष्टो एवासौ शुद्धुन्मः परवीरः अपश्यत् स्त्रियम् आत्मनम् अश्वन् अश्वश्च बड़वाम् निप तस्मिन् प्रविष्टो एवासौ शुद्धुन्मः परवीरः अपश्यत् स्त्रियम् आत्मानम् अश्वश्च बड़वाम् निप तथा तदनुगः सर्वे आत्मलिङ्गो विपर्जयम् दृष्ट्वा विमनसो अभून् दृष्टा विमनसो अभुवन् वीक्षमाणः परस्परं श्रीरजुवाच कथम् एवं गुणो देशः केनो वा भगवान् कृतः प्रश्नम् एनं समाचक्षु परं कौतूहलं हीन श्रीसुकवाच एकदा गिरीशं द्रष्टुं ऋषयः तत्र सुव्रतः श्रीसुकवाच एकदा गिरीशं द्रष्टुं मृषयोस्तत्र सुव्रतः दिशो वितिमीराभासः कुर्वन्तः समुपागमन् तानो विलक्ष्याम्बिका देवी विवसा बिडिता भृशं भर्तुरङ्ख्यात् समुत्थाय निबीम् आश्वथोपर्जधात् ऋषयो ओपि तयोर्वीक्षो प्रसंज्ञं रममानयो निवृतः प्रजुयुस्तस्मात् नरो नारायणश्रमं तदीदं भगवानाहो प्रियायः प्रियकाम्य स्थानं य प्रविवेशेतत् स वै योषित् भवेद् इति ततो ऊर्ध्वं वनं तद् वै पुरुषा वर्जयन्ति सा चानुचरो संयुक्ता विचचारो तद् विचचारो वनाद्वनम् अथो तमाश्रमाभ्यासे चरन्तीं प्रमोदोत्तमं स्त्रीभिः परिवृतां भिक्षो चकमे भगवान् बुधः शापि त्वं चकमे शुभ्रु सोमराजो सुतं पतिं
Satasyam janayamasu pururabho samatmajam evam strityam anupraptaho suddunmo manabho nipo sasmaru sakulacharyam vasishtam iti susrama Shataso tandasam drishta kripaya brisho pidita shuddhunmasyasana pungstam upadhavato sankaram tushtottasmai sa bhagavan rishaye priyamabahan sancha bacham ritam Kuruvan idam aho vishampati masham pumano sa bhavita masam stri tabu gotraja ityam bevastaya kamam sudyunmo avatu medinim acharyano gruhat kamam labdhya pungstam bevastaya palaya maso jagati nabhanandam smatam pajaha Acharyanugrahat kamam labdhya pungstam vyavasthaya palayamaso jagatim nabhyanandam smatam praja tasyotkalo gayo rajan vimalascha trayo sutah dakshina patho rajano babhubhur dharmo vatsala tatah parinate kale Pratishthano patihi prabhu pururavasa utsrijya gang putra yogato banam iti simad bhagavati mahaparipalamsa sangitayam vajyasikshyam nabamskandhe ilopakshane prathamodhayo samaptah iti simad bhagavati mahaparipalamsa sangitayam vajyasikshyam nabamskandhe ilopakshane prathamodhayo samaptah अथो श्रीमद् भागवत महापुरे परमहंस संहितायां वैयासिकां नवमस्कन्धे द्वितीय अध्यायः प्रारम्भः शिशुकुवाच एवं गथेत सुद्युम्ने मनोर्वैवस्वतः सुते पुत्रकामः स्तपस्ते पे यमुनायं सतं समा शिशुकुवाच एवं गते अथो सुद्युम्ने मनोर्वैवस्वतः सुते पुत्रो कामः स्तपोस्ते विजमुनायं सतम समा ततो अजन्मो अनुर्देवं अपत्वार्थं हरिं प्रभुं इक्षाकुर पूर्वजान पुत्रान लेवे सदृशानो दश ततो अजन्मो अनुर्देवं अपत्वार्थं हरिं प्रभुं इक्षाकु पूर्वजानो पुत्रानो लेवे सदृशानो दश स्पृशद्विषद्रस्तु मनो पुत्रो गोपालो गुरुना कृतः पलयामासो गाय जत्तु रात्रं विरासनो व्रतः एकोदा प्राविशत् कुष्ठं सार्दुलो निशीवर्षति सयाना गाव उत्थायो भ्रीशार्ता बभूभूर्ब्रजे बभ्रमूर्ब्रजे एकदा प्राविशत् गोष्ठं शार्दूलो निशी वर्षति सयाना गावो उत्थायो भीतास्ता बभ्रमूर्ब्रजे एकदा जग्राहो बलवान् सा चुक्रोशो भयातुरा तस्यास्तु क्रन्दितम् श्रुत्या प्रिषद्धो अनुससारः खर्गम अदायो तरसा प्रलीन उडुगने निशि अजानन अनिच्छन्यो उद्भ्रव्यो शिरः सार्दूलशङ्कया खर्गम अदायो तरसा प्रलीन उडुगने निशि अजानन अनिच्छन् उद्भ्रव्यो शिरः सार्दूलशङ्कया व्याघ्रयोऽपि बृक्निन्नो श्रवणो निस्त्रिंशाग्रहतस्ततः निश्चक्रामो भृशं भीतरक्तं पतिमुत्सृजन् मन्नमानो हतं व्याघ्रं
Spishadra Parabiraha Adrakshitsa Hatam Babrum Bushtayam Nishi Dukshitaha Tang Shashapa Kulajarjo Kritagasam Akamataha Na Khatrabandhu Shudratvam Karmana Bhavita Madhuna Evam Saptastu Guruna Pattagrinnad Kritanjalihi Adharayat Bratam Viro Urdhoreta Muni Priyam Vasudeva Bhagavati Sarvat Mani Pari Amali Ekanti Tvam Gato Bhaktya Sarva Bhuto Surhit Samaha Vimukta Sangho Santyatma Sangjata Aksho Aparigra Jadrichayopapannena Sankalpayan Vritti Manaha Atmanya Atmanam Adhayo Jnana Trittaha Samahitaha Vichacharo Mahim Etam Jadando Vadir Akriti Evam Evam Vritto Banam Gatya Drishtva Dabagni Muthitam Teno Upo Yukto Karano Brahmo Prapo Paramuni Evam Vritto Banam Gatya Drishtva Dabagnim Uthitam Teno Po Yukto Karano Brahmo Papo Paramuni Evam Vritto Banam Gatya Drishtva Dabagnim Uthitam Teno Po Yukto Karano Brahmo Papo Paramuni Kavihi Kavihi Kaniyano Kavihi Kaniyano Visayeshu Nispriho Visijja Rajyam Saho Bandhu Bhirbanam Nivesha Chitte Purusham Sarochisam Vivesho Kaishoro Vayaha Param Gataho Karushat Manuvadasana Karushaha Khatra Jatayu Uttara Pathago Patho Guptaro Brahmana Dharma Vatsala Drashta Drashtor Abhut Khatram Brahma Bhuyam Gatam Kito Nirgasho Vangshah Samatir Bhuto Jyotis Tato Vasu Vasaho Pratikas Tat Putro Ogho Vanu Ogho Vat Pita Kanya Choghovati Namo Kanya Choghovati Namo Sudarshanam Ubahotam Chitro Seno Narishantyad Chitro Seno Narishantyad Drikshos Tasho Shuto Abhavat Tasho Midangs Tataho Purno Indra Senos Tu Tatsuta Bati Hotrastu Indra Senat Tasho Shatta Srava Abhut Shuta Sravaha Shuta Hastasho Bedo Datta Hostatu Abhavat Tato Agni Vesho Bhagavan Agni Swayam Abhut Suta Kanino Iti Vichato Jatu Karno Mahan Rishi Tato Brahmakulam Jatam Agni Vishayan Nipa Narishantvan Vayam Prakto Dishto Bangsho Matahan Srino Nabhaga Nabhago Dishto Putra Anyaha Karmana Vaishyatam Gataha Bhalandanaha Sotahastasyo Batso Pritir Bhalandanat Batso Pritihe Sotaha Prangshuhus Tatsutam Pramiti Vidu Khanitraha Pramati histasma chakshusha atho bibingshati bibingshati shuto ramba khanitretro asho dharmikaha karandhamo maharajo tashashid atmajo nipaha tasha bikshit shuto yaso marottas chakravarti abhut sangvarto ajajayat jangvai Mahayagyangi rasaha sutaha marottasyo yathayagyo na tathanyo asti kaschana sarvam hiranmayam tu asit yat kinchahastasyo shovanam
अमराद्दि इंद्रो सोमेन दक्षिणाभिर्दिजातयोः मरुतः परिवेष्टारो विश्वे देवः सभासदः मरुतश्योदमः पुत्रः तस्याशित् राजवर्धनः सुधृतिः तत्सूतो यज्ञे सौधृतेयो नरः सुतः तत्सुतः केवलहस्तस्माद्धुन्धुमारो वेगवांस्ततः बुधः स्तस्याभवत् जशो त्रिनो बिन्दुर्महीपतिः त्वं भेजे अलम्बुषा देवी भजनीय गुणालयं बराप्सरा यतः पुत्रः कन्या च एलबील अभवत् तस्याम् उत्पादयमासो विश्रवाद् धनदं सुतः सुतं प्रदायो विद्यां परमं ऋषिर्जोगेश्वरः पितुः विशालः शून्यो बन्धुश्च धूम्रो केतुश्च तत्सुतः विशालो वंशो कित्राजो वैशालिं निर्ममे पुरीं हेमोचन्द्रः सुतःस्तस्य धूम्राक्षःस्तस्य चात्मजो तत्पुत्रात् संयमाद् आसीत् कृशासो सहोदेवयः कृशाशात् सोमो दत्तो अभूत् जो अश्व मेधैरिडस्पतिम् इष्ट्वा पुरुषं मापाग्रं गतिं जोगेश्वराश्रितं सोमो दत्तिस्तु सुमतिः स्तत्पुत्रो जनमेजयोः एते विशाला भूपालस्त्रिणो बिन्दोर्जसूधरः इति श्रीमद्भागवत महापुराणे परमहंससंहितायां वैयासिकचन्नवमस्कन्धे द्वितीयोऽध्यायः समाप्तः। अथो श्रीमद्भागवत महापुराणे परमहंससंहितायां नवमस्कन्धे तृतीयोऽध्यायः प्रारम्भः। श्रीशुक उवाच सर्यातिर्मनवो राजा ब्रह्मिष्टः संभो संबभूवः जो वा अङ्गिरसं सत्रे द्वितीयं महरुचिवानो सुकन्या नामो तस्याशित् कन्या कमललोचना तया स्वार्धं वनो गतो हि अगमत् च वनाश्रमं सा सखिभिः परिवृता विचिन्वन्ति अङ्घ्रिपानुवने बल्मीकरन्धे ददृशे खद्यते इव ज्योतिषी ते दैवोचोदिता बाला ज्योतिषी कण्टकेन वै अविद्वद्मुग्धभावेन शुश्राव्यौ अश्रीक् ततो वही सकित्मुत्रो निरोधो अभूद् सैनिकानाञ्च तत्क्षणात् राजर्षिस्तमुपालक्षो पुरुषानो विस्मितो अभूवृत् अपि अभद्रं न जुष्माभिर् भार्गवस्य विचष्टितं व्यक्तं केनापि नस्तस्य कृतम् आश्रमदूषणं सुकन्या प्राहु पितरं भीता किञ्चित् कृतं मया दे ज्योतिषी अजानन्त्या निर्भिन्ने कण्टकेन वै दुहितुस्तद्वचः श्रुत्या सर्यातिर्जातसाधसः मुनिं प्रसादयामासो वाल्मीकान्तर्हितं सनै तम् अभिप्रायम् आज्ञाय प्रदाद्दुहितरं मुनेः कृच्छात्मुक्तोऽस्तम् आमन्त्रो पूरं प्रायत्समाहितः सुकन्या चाबनं प्राप्य पतिं परमकोपनं प्रणयामासु चित्तज्ञा अप्रमात्यानुवृत्तिभिः सुकन्या चाबनं प्राप्य पतिं परमकोपनं प्रणयामासु चित्तज्ञा प्रमात्यानुवृत्तिभिः कस्यश्चित्तु अथो कालस्य नाशत्तौ आश्रमागतौ तौ पूजयित्वा प्रवाचो वयो मे दत्तोमीश्वरो गृहं ग्रहीष्ये समस्य यज्ञे
बाम बाम बामोपि सोमपा गृहं ग्रहिष्ये समस्य यज्ञे बामोपि असमोपा क्रियतां मे वयोरूपं प्रमोदानं जदीप्सितं बालम इति उचूर विप्रम अभिनंदो भिषकतमो निमज्जतां भवान अस्मिन् हृदे सिद्धो विनिर्मिते इत्युक्तो जरयाग्रस्तो देहो धमनी संततः हृदं प्रविवेशतो अश्विभां बलिपलित विग्रह पुरुषास्त्रयो उत्तस्तुरपिच्छा बनिता बनिता प्रियः पद्मस्रजः कुंडलिनस्तुल्यो रूपः सुभाससः तानो निरीक्षो बरारो स्वरूपानु सूर्यवर्चस अजानति पतिं साध्वी अश्विनौ शरणं जजौ दर्शयित्वा पतिं तस्मै तस्यै पाति व्रतेन तोषितौ ऋषि महामंत्रो यजतुर्भिमानेन त्रिविष्टवं जक्षमानो अथो सरयातीर्श्यावनस्वाश्रमं गतो ददर्श दुहितुः पार्श्वे पुरुषं सूर्यवर्चसं राजा दुहित्वरं प्राहो कृतो पादाभिवन्दनम् आशीषस्याप्रयुञ्जनो नातिप्रितो मना इवो चिकीर्षितं ते किमिदं पतिस्त्वया प्रलम्बितो लोको नमस्कृतो मुनि यत्त्वं जराग्रस्तः मसत्यसत्यमं विहाय जारं भजसे अमुं मद्धगं कथं मतिः स्ते अवगतान्यथा सतां कुलो प्रसुते कुलदूषणं तु इदं बिभर्षि जारं जद् अपत् जद् अपत्रपा कुलं पितश्चो भर्तुश्चो नयसि अधस्तमः एवं ब्रुवानं पितरं स्मयमाना शुचिस्मिता उवाच तातो यमता तवैष भृगुनन्दन सशंस पित्रे त्वत्सर्वं वयोरूपाभिलम्बनं विस्मितः परमप्रीतः स्तनयां परिससज्जे सोमेन जाजयन वीरं गृहं समस्तो चाग्रहीत् अशोमोपोरोऽपि अश्विनो श्यापनः सेन तेजसा हन्तुं तम् आददे वज्रं सद्य मन्नुरमर्षितः सवज्रं स्तम्भयामासो भूयं भूयम् इन्द्रस्य भार्गवः अन्ययानं स्ततो सर्वे गृहं सोमस्य चाशिनः भिषजौ इति यत्पूर्वं सोमाहुत्या बहिष्कृतौ उत्यानो बर्हिरानर्तौ भूरिषेण इति स्त्रयः सर्यातेरभवत्पुत्रा आनताद्रे बतो अभवत् सोऽन्तः समुद्रनगरीं विनिर्माय कुशस्थलीम् अस्थितो अभुक्तो विषयान् अनर्थादीन अरिन्दम तस्यो पुत्रो शतं यज्ञे ककुद्मी ज्येष्ठोमुत्तमं ककुद्मी रेवतीं कन्यां शम्यादायो विभुं गतः पुत्रा वरं परिपष्टुं ब्रह्मलोकम् अपावृतम् आवर्तमाने गंधर्वे स्थितो अलब्ध क्षण क्षण तदंतो आद्यमानम् स्वाभिप्रायं न वेदयत् तत्श्रुत्वा भगवान् ब्रह्मा प्रहसोतम् उवाचः अहो राजन् निरुध्यास्ते कालेन हृदि ते कृतः तत्पुत्रो पौत्रो नो नप्त्रीणां गोत्राणि
चौनो श्रृणमहि कालो अभियातः स्त्रीनो वचतुर्युगो विकल्पितः तदगच्छो देवो देवांशो बलो देवो महाबलः कन्या रत्नमिदं राजन् नरो रत्नायो देहि भो भुवो भारावतारायो भगवान् भूतभावन अवतीर्णो निजांसेन पुण्यश्रवण कीर्तन इत्यादिष्टो अभिवंद्याजं नीपः स पुरमागत त्यक्तं पुण्यो जनत्राशाद् भातृभिर् दृक्षो दृक्षावस्थितोई सूतं दत्यानवद्यांगिं बलायो बलशालिने बद्रियाक्षं गतो राजा तप्तं नारायणाश्रमम् इति श्रीमद्भागवतजी महापुराणे परमहंस संहितायां वैयासिक्यां नवमस्कन्धे तृतीयोऽध्यायः समाप्तः। अथो श्रीमद्भागवत जी महापुराण परमहंस संहितायां वैयासिक्यां नवमस्कन्धे चतुर्थोऽध्यायः प्रारम्भः। श्री शुक उवाच ना भागो न भागापत्यं जं ततो भातरः कविं जविष्टं व्यभजनो दायं ब्रह्मचारिणम् आगतं भ्रातरः अभाक्तो किं मह्यं भजाम पितरं तव त्वं माम आर्यः तथा अभाक्षुर्मा पुत्रको तदा वृथा इमे अंगिरसः सत्यम् आशते अद्दो सुमेधसः षष्ठं षष्ठं उपेत्ताहो कवे मह्यन्ति कर्मणि त्वां त्वां संशयो सुक्ते देहे विश्वो देवे आत्मनः ते सर्यन्तो धनं शत्रु परिशेषितमात्मनः दास्यन्ति ते अथो तानार्च्छ तथा स कृतवानो यथा तस्मै दत्त्वा ययुः सर्गं ते शत्रो परिशेषणं तत्कश्चिद् शिक्करिष्वन्तं पुरुषः कृष्णो दर्शनः उवाचोत्तरतो अभ्यत्तो ममेदं वास्तुकं वसु ममेदं ऋषिभिर्दत्तमिति तर्हि स्म मानव शत्नौ ते पितरि प्रश्नः पृष्टवान् पितरं तथा यज्ञ वास्तुगतं सर्वं उच्छिष्टं ऋषयोः कचित् चक्रुर्हि भागं रुद्रायो स देवः सर्वो सर्वम् अर्हति नाभागस्त्वं प्रणम्य आहो तवेश कीलो वास्तुकम् इत्याहो मे पिता ब्रह्मन् शिरसा त्वं प्रसादये जत्ते पितावद्धर्मं त्वञ्च सत्यं प्रभाससे ददामि ते मन्तद्रीशो ज्ञानं ब्रह्म सनातनं गृहानुद्रवीणं दत्यं मत्सत्रो परिशेषितम् इत्युक्त्वान्तर्हितो रुद्रो भगवान् धर्मवत्सलः य एतत् संस्मरेत् प्रातः सायञ्च सुसमाहितः कविर्भवति मन्त्रज्ञो गतिञ्चैव तथात्मनः न भागाद् अम्बरीशो अभूत् महाभागोवतः कृति नास्पृशत् ब्रह्मशापो अपि जन्म प्रतिहतः क्वचित् श्रीराजवाच भगवन् श्रोतुमिच्छामि राजर्षेस्तस्य धीमतः न प्राभूद् यत्रो निर्मुक्तो ब्रह्मदण्डो दुरतयो। शिशुकुवाचो अम्बरीशो महाभागः सप्तो दीपवतीं महीम् अव्यायञ्च श्रियं लब्ध्वा विभवञ्चातुलं भुवि मेने अतिदुर्लभं पुंसां सर्वं तत्सप्नु संस्तुतम्
vidyano vibhavo nirvanam tamo visati atpumano vasudeve bhagavati tad bhakti su cha sadusu prapto bhavam param visham jenedam lashtobasmritam shabai manah krishna padarabindayur vachansi vaikunta gunanuvarnane karau harir mandiro marjinadishu shutim chakaruchyuto satkathodaye mukundo lingalaya darshane drishau tadvitto gatto sparshe anga sangamam ghrananca tatpada saroja saurave shimattulasyarasanam tadarpite padau harehe khetro padanu sarpane siro rishikesho padabibandane kamancha dasse natu kama kamaya jathottamo sloko janasrayarati evam sadakarmo kalapamatmanah pari adhiyagye bhagavati adakshaye sarvatma bhavam vidadhat mahimimam tannishto vipravihito shashasa ije ashwamedhai radhiyagyam isvaram mahabibhutte po chitango dakshinai ije ashwamedhai radhiyagyam isvaram mahabibhutto po chitango dakshinai tatoir vasishta sito go gotamadibhir ततोइर वशिष्ठा सीतो गौतमादिभिर् धन्यानि अभिस्रोतमसु सरस्वतीं तस्यो क्रतुषु गीर्वाणैः सदस्या ऋतिजो जनः तुल्यो रूपाश्चानिमेषा वैद्रीशन्तो सुवाससः सर्गो न पार्थितो सर्गो न सर्गो न पार्थितो यस्सो मनुजैर अमर प्रियः श्रेण्वद्भिरुपो गायद्भिरुत्तमः श्लोको चेष्टितं संवर्धयन्ति यत्कामः सा राज्ये परिभाविताः दुर्लभा नापि सिद्ध्यानां मुकुन्दं हृदि पश्यतः स इत्त्वं भक्तियोगेन तपोयुक्तेन पार्थिवः सधर्मेण हरिं प्रिणन् सर्वानो कामानो सनैर्जहु गृहेषु दारेषु सुतेषु बन्धुषु दीपोत्तमम् अश्यन्दनो बाजी वस्तुषु गृहेषु दारेषु सुतेषु बन्धुषु दीपोत्तमश्यन्दनो बाजी वस्तुषु अक्षर्यरत्नाभरणाम्बरादिषु अनन्तकोशेषु अकरोद् असन्मतिं तस्मादाद् हरिश्चक्रं प्रत्यनीको भयावहम् एकान्तभक्तिभावेन प्रीतो भक्ताभिरक्षणं आरिराधयिषु कृष्णं महिषो तुल्यशीलया युक्तः स्वंवत्सरं वीरो दधारो द्वादशी व्रतं व्रत्वान्ते कार्तिके मासि तिरात्रं समुपोषितः स्नातः कदाचित् कालिन्द्यां हरिं मधुवने अर्चयत् महाभिषेको विधिना सर्वोपस्कर संपदा अभिशिच्छाम्बराकल्पैर् गन्धो माल्यार्हनादिभिः तद्गतान्तरभावेन पूजयामास केशवं ब्रह्म्यानंश महाभागान् सिद्ध्यार्थानपि भक्तितः गवां रुक्मो विषाणीनां रूप्याङ्घ्रीणां सुवाससं पयोः शीलोपयोरूपो वत्सोपस्करो सम्पदां गवां रुक्मो विषाणीनां रूप्याङ्घ्रीणां सुवाससं पयोः शीलोपयोरूपो वत्सोपस्करो सम्पदां प्राहीनो
साधु विप्रेभ्यो गृहेशो न्यार्बुदानि शठो भोजयित्वा द्विजान अग्रे स्वादु अन्यं गुणवत्तमं लब्धो कामैरनुज्ञातः पारोनायोपचक्रमे लब्धो कामैरनुज्ञातः पारोनायोपचक्रमे तस्यो तर्हि तिथिः साक्षात् दुर्वासा भगवान् अभूत् तम आनर्च अतिथिं भूपः प्रत्युत्थानासनार्हनै जजाचे अभ्यो वहारायो पादमूलम् उपागतः प्रतिनन्दो स्वतां जचयाम कर्तुम् आवश्यकं गतो निममज्जो बृहद् धायन् कलिन्दी सलिले शुभे मुहूर्तार्धावशिष्टायं द्वादश्यां पारणं प्रति चिन्तयामासु धर्मज्ञो द्विजयैस्तद्धर्मसङ्कटे ब्राह्मणातिक्रमे दोषो द्वादश्यां यत् अपारणे यत् कृत्वा साधु मे भूयाद् अधर्म वा न मां स्पृशेत् अम्बसा केवले नाथ करिष्ये व्रतपारणम् आहुर अववक्षं विप्रा हि अशीतो नाशीतञ्च तत् इत्वापह प्राशो राजर्षि चिन्तयन् मनसाच्युतं प्रत्याचष्टो कुरुश्रेष्ठो द्विजागमनमेव स दुर्वासा जमुनाकुलात् कृतावश्यको आगतः राज्ञाभिनन्दितः स्तस्यो बुबुदे चेष्टितं धिया मन्नुना प्रचलत् गात्रो भ्रूकुटिकुटिलाननः भुवक्षितश्च सुतरां कृताञ्जलिम् अभाषत अहो अस्सो निशंसस्य श्रियन्मत्तस्य पश्यतो धर्मो व्यतिक्रमं विष्णुरभक्तस्य ईशमानिनः जो माम् अतिथि मायातम् आतिथ्येन निमन्त्र च अदत्या भुक्तो मांस्तस्य शब्दस्ते दर्शये फलम् एवं ब्रुवाणो उत्कृतो जटां रोषो प्रदीप्तितो एवं ब्रुवाणो उत्कृतो जटां रोषो प्रदीप्तितः एवं ब्रुवाणो उत्कृतो जटां रोषो प्रदीप्तितः तया स निर्ममे तस्मै कृत्वां कालानलोपमं तम आपतन्तिं जलन्तिं अशीहस्तां पदाभुवं वेपयन्ती समुद्भिक्षो न चचालो पदात्निपः प्रागद्दिष्टं भृत्तो रक्षायं पुरुषेण महात्मना ददाहो कृत्यां त्वं चक्रं क्रुद्धाहीमिव पावक प्राग्दिष्टं भृत्तरक्षायं पुरुषेण महात्मना ददाहो कृत्यां तां चक्रं क्रुद्धाहीमिव पावकः तदभिद्रवत् उद्विक्षो स्वप्रायस्वञ्चो निष्फलं दुर्वासा दुद्रुवे भीतो दिक्षु प्राणो परिप्सया त्वम् अन्नधावद् भगवद् रथाङ्गं दावग्नि ऊर्ध्वतो सीको जताहिं त्वम् अन्नो धावद् भगवद् रथाङ्गं दावग्नि ऊर्ध्वतो सीको जताहिं तथानुशक्तं मुनि भिक्षमानो गुहां बिभिक्षु प्रससारो मेरुः दिशो नवहोक्षां विवरानो समुद्रानो लोकानो स्वपलां स्त्रीदीवं गतुः स ततो जतो यतो धा
जतो यतो धावति तत्र तत्र सुदर्शनम दुष्प्रोहम ददर्शो अलब्धनाथः सतत अलब्धनाथः सतदा कुतश्चित् संस्त्रस्तचित्रो अरणमेशमानः देवं विरिञ्चं समगाद दिधास्त्राहि आत्मने अजीत तेजसो माम अलब्धनाथः अलब्धनाथः स यदा कुतश्चित् संस्तत्वचित्रो अरणमेशमानः देवं विरिञ्चं समगाद दिधास्त्राहि आत्मजोने अजीतो तेजसो माम श्री ब्रह्मवाचो स्थानम मदीयम सहो विश्वमेतत् क्रियावसाने दीपरार्दो संगे भ्रूभृंगो मात्रेण हि संधिदिदक्षो श्री ब्रह्मवाचो स्थानम मदीयम सहो विश्वमेतत् क्रीडावसाने दीपरार्दो संगे भ्रूभृंगो मात्रेण हि दीधक्षो कालात्मनो जस्सो तिरो अभविष्यत् अहम् भवो दक्षो भृगुपदानः प्रजेशो भूतेशो सुरेश मोक्षः सर्वे वयम् जन्नियमम् प्रपन्यामूर्धि मूर्ध्यार्पितम् मूर्ध्यार्पितम् लोकहितम् वहामो प्रत्याख्यातो विरिञ्चेन विष्णुचो उपतापितः दुर्वासः शरणं यातः सर्वं कैलासो वासिनं श्री शंकुर्वाचो वयं न तातो प्रभवामो भूमि यस्मिन् परि अन्ययोपि अजीवकोशाः भवन्ति कालेन भवन्ति हीदृशः सहस्रशो यत्र वयं भ्रमाम अहम् सनत्कुमारस्य नारदो भगवान् अजहो कपिलो अपांतरतमो देवलो धर्मो आसुरिः मरीचि मुखाश्चान्ये मरीचि मुखा मरीचि प्रमुखाश्चान्ये मरीचि प्रमुखाश्चान्ये सिद्धेशः पारदर्शनः विदामुन वयं सर्वे जन्मायां मायया वृता तस्यो विश्वेश्वरस्येदं तस्यो विश्वेश्वरस्येदं शस्त्रं दुर्विषहं हिन तस्यो विश्वेश्वरस्येदं शस्त्रं दुर्विषहं हिन त्वमेव शरणं जाहि हरिस्ते शरणं विधास्यति ततो निराशो दुर्वासः पदं भगवतो जजो वैकुण्ठाख्यं जद् अध्यासे श्रीनिवासः श्रियासः संदज्यमानो अजितो शस्त्रो वह्निना तत्पादमूले पतितः सविप्योऽथु अहाच्युतान्तो सदीप्सितः प्रभो कृतागसम् माहुबो हि विश्वभावन अजानताते परमानुभावं कृतं मयाघं भवतो प्रियानां विदेहि तस्यापचितिं विधातोर्मुच्येतो जन्नाम्नि उदिते नरको योऽपि श्री भगवान् वाचो अहम् भक्तपराधीन हि अस्वतंत्र इव दियो साधुवीरग्रस्तहृदयो भक्तैर्भक्तो जनो प्रियः नाहम् आत्मनम् आशासे नाहम् आत्मानम् आशासे मद्भक्तैर्साधुभिर्विना श्रियञ्चात्तान्ति किं ब्रह्मन् येषां गतिरहं परा जे दारागारु पुत्वाप्तो प्राणानो वित्तमिमं परमं हित्वा मां शरणं यातः कथं तां त्यक्तुमुत्सहे मयि निर्बन्धहृदया साधवो समदर्शनः वशे कुर्वन्ति मां भक्त्या सत्स्त्रियः सत्पतीं यथा
मत्सेवया प्रतितम ते सालोक्यादि चतुष्टयम् नेच्छन्ति सेवया पूर्णा कुतो अन्यत् कालो विप्लुतम् साधुभु हृदयम् मह्यम् साधूनाम् हृदयं तु अहम् मदन्यते न जानन्ति नाहं तेभ्यो मनागपि उपायं कथयिष्यामि तवो विप्रो शृणुष्व त्वत् अयम् हि आत्माभिचारस्ते यतस्त्वं जाहि माचिरं साधुषु प्रहितं तेयः प्रहर्तु कुरुते अशिवं तपो विद्वा च विप्राणां निःश्रेयसो करे उभे ते एव दुर्विनीतस्य कल्पते कर्तुरन्यथा ब्रह्मस्तदगच्छो भद्रं ते नाभागो तनयं नृपं क्षमापयो महाभागं ततो शान्तिर्भविष्यति। इति श्रीमद्भागवत महाप्रभु परमहंस संहितायां वैयासिक्यां नवमस्कन्दे अम्बरीशो चरिते चतुर्थोऽध्यायः समाप्तः। अथो श्रीमद्भागवत महाप्रभु परमहंस संहितायां वैयासिक्यां नवमस्कन्दे पञ्चमोऽध्यायः प्रारम्भः। शिशुकुवाच एवं भगवता दिष्टो दुर्वासाश्चक्रतापितः अम्बरीशम् उपावृत्तो तत्पादौ दुःखिताग्रहीत् तस्यो सद्यम् अमाभिक्षो पादस्पर्शो विरज्जितः अस्ताभित्तादहरेरस्त्रम् कृपया पीड़ितो भृशं श्यंबरीसुवाच त्वं अग्निर्भगवान् सूर्यस्त्वं सोमो ज्योतिषां पतिः त्वं आपस्त्वं क्षितिर्भौमो वायुर्मत्तेन्द्रियाणि च सुदर्शनो नमस्तोभ्यां सहस्रारच्युतो प्रिय सर्वास्त्रोघ्यातिनो विप्रायो स्वस्ति भूया इडस्पति त्वं धर्मस्त्वं अमृतं सत्यं त्वं यज्ञो अखिलयज्ञभुक् त्वं लोकपालः सर्वात्मा त्वं तेयः पौरुषं परं नमः सुनाभाखिलधर्मसेतवे हि अधर्मशीलासुरो धूमकेतवे त्रैलोक्यो गोपायो विशुद्धो वर्चसे मनोजवायाद्भूतकर्मणे गृणे तत्तेजसा धर्ममयेन संहृतं तमः प्रकाशश्चो दृशो महात्मनं दुरत्तयोस्ते महिमा गीरां पते तद्रूपमेतत् शतशतपरावरं यदा विसृष्टोस्त्वम् अनंजेन वैवलं प्रविष्टो अजितो दैत्यदानवं तदा विसृष्टोस्त्वम् अनंजननेन वैवलं तदा विसृष्टोस्त्वम् अनंजननेन वैवलं प्रविष्टो अजितो दैत्यदानवं बाहुदरोर्वरङ्घ्री शिरोधराणि वृश्चन् अजस्रं प्रधने विराजसे स्वत्वं जगत्रानो खलो प्रहानये निरूपितः सर्वोषहो गदाभृता विप्रसो च अस्मत् कुलो दैवहेतवे विदेही भद्रं तदनु ग्रोहिन यदि अस्ति दत्तमिष्टं वा सधर्मो वा सनुष्ठितः कुलं न विप्रोद्वैवाञ्चेत् चेतात् द्विजो भवतु विजरः यदि नो भगवान् प्रीतो एकः सर्वो गुणाश्रयः सर्वो भूतात्मभावेन द्विजो भवतु विजरः। श्रीसुकुवाच इति संस्तुवद्वो राज्ञो विष्णुचक्रं सुदर्शनं आशामत् सर्वतो विप्रं
प्रदहत राजो जचाया श्री सुखवाच इति संस्तु बतोराज्ञो इति संस्तु बतोराज्ञो विष्णु चक्रम सुदर्शनम आसम्याद सर्वतो विप्रम प्रदहाद राजो जचाया स्वमुक्तो अस्ताग्नि स्वमुक्तो अस्ताग्नि तापेन दुर्वशः स्वस्तिमांस्ततो प्रशशंस तमोर्विषम जुंजानो परमाशीषः श्री दुर्वास वाचो अहो अनंत दासानां महात्यं दृष्टमद्दमे श्री दुर्वास वाचो अहो अनंत दासानां महात्यं दृष्टमद्दमे कृतागसोपि तद्राजन् मंगलानि शमीहसे दुष्करः कोनु साधूनां दुष्टाज्यो वा महात्मनां ज्वै संगृहीतो भगवान् सत्ततां ऋषभ हरिः तन् जन्यामो श्रुतिमात्रेण पुमान् भवति निर्मलः तस्यो तीर्थपदः किं वा दासानाम् अवशिष्यते राजन् अनुगृहीतो अहम् तयाति करुणात्मना मद अघम् पृष्ठतः कृत्वा प्राणा जन्मे अभिरक्षिता राजा तम अकृताहारो राजा तम अकृताहारो प्रत्यागमनो कांखया चरणो उपसंगृह्यो प्रासादो समभोजयत् सो अशित्वाद्रितो मानितम् आतिथ्यम सर्वकामिकम् तृप्तात्मा नृपतिं प्राहु भुज्यतामीति सादरम् प्रीतो अस्मि अनुगृहीतो अस्मि तबो भागवतस्य वै दर्शन स्पर्शनालापै रातिथ्येनात्मो मेधसा कर्मा बदातमेतत् ते गायन्ति शास्त्रीयः मो कीर्तिम् परम पुण्यांच की कीर्तयिष्यति भूरि अयम् श्री सुकुमार जो एवं संकीर्त राजान दुर्वासः परितोषितः जजो विहाय सामंत्रो ब्रह्मणो ब्रह्मलोकम् अहेतुकम् श्री सुकुमार जो एवं संकीर्त राजानम् दुर्वासः परितोषितः जजो विहाय सामंत्रो ब्रह्मलोकम् अहेतुकम् संवत्सरो अत्तगात्वावत् यावता नागतो गतो मुनिस्तद्दर्शनाकांक्षो राजा अवभक्षो बभूव गते अतो दुर्वाससि सांबरीशो द्विजो उपो जुगाति पवित्रम् आहरत् ऋषेर्विमोक्षम् व्यासनंच भिक्षो मेने स वीर्यंच परानुभावम् एवं विधानेक गुणः स राजा परात्मनि ब्रह्मनि वासुदेवे क्रियाकलापै समबाहो भक्तिं जजौ विरिञ्चात् निरयांश्चकारो श्री सुकुवाचो अथाम्बरीशस्तनयेषु राज्यं समानशिलेषु विसृज्यो धीरः वनं प्रविवेशात्मनि वासुदेवे मनो दधतस्तद्गुणप्रवाहो श्री सुकुवाचो अथाम्बरीशस्तनयेषु राज्यं समानशिलेषु विभज्य धीरः वनं विवेशात्मनि वासुदेवे मनु दधत् हस्तगुणप्रवाह इति एतत् पुण्यामाख्यानम् अम्बरीशस्य भूपतिः संकीर्तयन् अनुधायन् भक्तो भगवतो भवेत् अम्बरीशस्य चरितं ये शृण्वन्ति महात्मनः
muktim prayanti tes sarve bhaktya vishnoho prasadatah. Iti Srimad Bhagavatam Mahaprabhu Paramahamsa Sanghitayam Vaiyasikyam Navamaskande Ambarisho Pakshanam Namo Panchamodayah Samaptah. Atho Srimad Bhagavatam Mahaprabhu Paramahamsa Sanghitayam Vaiyasikyam Navamaskande Shastro Odayah Prarambah Sesukvacha Virupah Ketumano Shambhur Ambarisho Sutastrayoho Virupat Sprishat Asho Abhut Tat Putrastu Rathi Ratah Rathi Taraswa Prajaswa Bharyayam Tanto Be Arthita Angira janayamaso brahma varchasino sutano ete khetro prasuta vai punahastva angira sahasritaha rathitaranam pravaraha khatro peta dijatayo khubatantu manorjagye ikhyakur ghranataha sutaha tasho putra sato jeshtha bikyukhi Nimi dandukaha Tesham purahas sta avabat Naryavarti nipanipo Tesham purahas sta avabat Naryavarti nipanipo Pancho bingshati Paschacha Trayo maddo apari annata Sa ekada Sa ekada astaka shadhi, sa ekada astaka shadhi, ikhyakuhu sumatadishat, sutamadishat, sa ekada astaka shadhi, ikhyakuhu sutamadishat, mangsam aniyatam medhyam, bikukhe gachamachiram, tatheti sa banam gatva, mrigano hatya, Kriyarhanu Shanto Bhubukshito Viraha Sasancha Adadat Apasriti Tatheti Sabhanam Gatya Mriganu Hatya Kriyarhanano Shanto Bhubukshito Viraha Sasancha Adadat Apasriti Sesham Nivedayamasa Pitre Teno cha tadguruho Sesham nivedayamasa pitre Teno cha tadguruho Choditaha prakshanayaho Dushtametat akarmanam akarmakam Sesham nivedayamasa pitre Teno cha tadguruho Choditaha prakshanayaho dushtametab akarmakam gatya putrasho tat karmo guru na abhihitam nipo deshat nisarayas nisarayamaso sutam takto vidhim rusha gyatya putrasho tat karmo guru na abhihitam nipaha deshat nisarayamaso sutam Takto bidhim rusha shatu vipreno shangvadam gyaponeno samacharan takta kalivaram jogi shatena mabapu jatpadam jatparam shatu vipreno shangvadam gyapokeno samacharan takta kalivaram jogi shatena abapu jatparam Pitari uparati abhyetto bikukhi prithivim imam sasodije harim jagyai shashadu iti vishutaha puranjaya hastasho shuto puranjaya hastasho shuto indrabaho iti iditaha kokutsta iti chapi uktoho srinu namani karmabhi Kritanto ashit samaro
कृतांतो कृतांतो आशित समरो देवानं सहो दानो भई प्रास्निग्राहो वृतो वीरो देवैद्वैतो पराजितै कृतांतो आशित समरो देवानं सहो दानो भई प्रास्निग्राहो वृतो वीरो देवैर्दैतो पराजितै वचनाद देवदेवस्य विष्णुर् विश्वात्मनः प्रभु बाहनत्ते वृतस्तस्य बभूवेन्द्रो महावृषः सन्यद्धो धनुर्दिव्यम् आदायो विशिखेन शिखान स्तूयमानः स्तम् आरुह्य जजुजुषु ककुदिस्थितः तेजस्वापायतो विष्णुः पुरुषस्य महात्मनो प्रातिच्यांगदिशि दैत्यानां नैरुण्यत् त्रिदशैपुरं तेजस्वापायतो विष्णुः पुरुषस्य महात्मनः प्रातिच्यांगदिशि दैत्यानां नैरुण्यत् त्रिदशैपुरं त्वैस्तस्य चाभूत् प्रधनं तुमूलं लोमहर्षणम् जमायो भल्लै रन्नयत् दैत्यानं जे अभि जुजुर्मृधे तस्येषु पाताभिमुखं जुगान्त्याग्निमिव उल्वनं विसृज्य दुद्दुबुर्दैत्या हन्नमानास् समालयं जित्वा पूरं धनं सर्वं सस्त्रीकं वज्रपाणये प्रत्ययच्छत् स राजर्षि रीतिनामभिराहितः पुरञ्जयस्य पुत्रो अभूद् अनेनास्तत्सुतः पृथु विश्वगन्धिस्ततश्चन्द्रो जुवनाश्वस्तु तत्सुतः श्रावस्तः तत्सुतो जेनो श्रावन्ति निर्ममे पुरी बृहदश्वस्तु श्रावस्तिस्ततो कुबोलायास कः यः प्रियार्थं पूतंकस्यो धुन्धु नामासुरबलि सुतानाम् एको विंशत्या सहस्रै रहनद्वृतः धुन्धुमारु इति ख्यातः तत्सूतास्ते च जज्जलुः धुन्धोर्मुखाग्निना सर्वे त्रयो एवावोषितः दिडाश्यः कपिलाश्यश्च भद्राश्य इति भारतो दिडाश्य पुत्रो हर्याश्च निकुम्भस्तत्सूतः श्रितः बहुलाश्यो निकुम्भस्यो कृशाश्यो अथाश्यो सेनजित् जुवानाश्च अभवत्तस्यो सो अनपत्तो वनं गतः भार्या असतेन निर्विन्नो ऋषयो अशो कृपालवः इष्टिं स्म वर्तयाञ्चक्रूरवेन्द्रिं ते सुसमाहिता भार्याया सतेन निर्विन्नो ऋषयो अशो कृपालवः इष्टिं स्म वर्तयाञ्चक्रूरवेन्द्रिं ते सुसमाहितः राजा तज्जज्ञौ सदनं प्रविष्टो निशीतर्षितः दृष्ट्वा शयानानो बृप्रांस्तानो प्रपौ मन्त्रोजलं स्वयम् उत्थितास्ते निशम्याथो बुदकं कलशं प्रभु प्रपच्छु कस्यो कर्मेदं पीतं पुंसवनं जलम् राज्ञा पीतं विदित्वा वै ईश्वरो प्रहीते नते ईश्वरायो नमश्चक्रुर्रहो दैव बलं
ततो कालो उपावृत्वे कुखिम निर्भिद्धो दक्षिणम जुवानाश्यस्य तनयश्चक्रवर्ती जजानः कं धास्योति कुमारो अयम स्तन्यम रुरुयते भृशम मंधाता वत्सो मारोदि मारोदीति इंद्रो देशीनि मदत् क्वं धास्योति कुमारो अयम स्तन्यम रुरुयते भृशम मंधाता वत्सो मारोदि रीति इंद्रो देशीनि अदत् न ममारो पिता तस्यो विप्रो देव प्रसादतः जुवानस्य अथो तत्रैव तपसा सिद्धिम् अन्वगात् त्रषद्दस्युरिति इन्द्रो अङ्गो विदधे नाम यस्य वै त्रषद्दस्युरिति इंद्रो अंगो विदधे नाम जस्व वै जस्मात्रशन्ति हि उद्विग्ना दस्यवो रावणादयो जौवनाश्यो अथो मंधाता चक्रोवर्ति अवनिम प्रभु सप्तदीपवतीमेक ससाच्युत तेजसा जौवनाश्यो अथो मंधाता चक्रोवर्ती अवनिम प्रभु सप्तोदीपवतीम एक ससाच्युत तेजसा ईजे च यज्ञम क्रोतुभिर आत्मो विद भूरि दक्षिणै सर्वो देवमयम देवम सर्वात्मकम मतिन्द्रियम ईजे च यज्ञम क्रोतुभिर आत्मो विद भूरि दक्षिणै सर्वो देवमयं देवं सर्वात्मकं मतिन्द्रियं द्रव्यं मन्त्रो विधिर्यज्ञो यजोमानस्ततोरित्यः धर्मो देशस्य कालस्य सर्वमेतद् यदात्मकं यावत् सूर्य उदेति स्म यावच्च प्रतितिष्ठति तत्सर्वं यौवनाश्यस्य मन्धातुः क्षेत्रम् उच्यते शशो बिन्दुर्दुहितरि बिन्दुमत्याम् अधात्नृपः पुरुकुत्सम् अम्बरीशं मुचुकुन्दं च योगिनं तेषां सस्यारः पञ्चाशत् सौहरिं बभ्रिरेपतिं यमुनान्तर्जले मग्न तप्यमानः परं तपः निवृत्तिं मीनो राजस्व दृष्ट्वा मैथुनधर्मिणः यमुनान्तर्जले मग्नः तप्यमानः परं तपः निवृत्तिं मीनो राजस्व दृष्ट्वा मैथुनधर्मिणः यातस्पृहो निपं विप्रः कन्यामेकम् अयाचत सोऽपि आहु गृह्यतां ब्रह्मन् कामं कन्या स्वयंवरे स विचिन्ता प्रियं स्त्रीणां जठरो अयं मसन्मतः स विचिन्ता प्रियं स्त्रीणां जठरो अहम् असन्मतः बलि बलि तु एयत्क इत्याहु प्रत्युदाहृतः साधयिष्ये तथात्मानं शूरस्त्रीणाम् अभीप्सितं किं पुनर्मनुजेन्द्राणाम् इति व्यवोषितः प्रभुः मनिः प्रवेशितः खत्या कन्यान्तः पूरं वृद्धिमत् व्रीतः स कन्याभिरेकः पञ्चाशतापरः तासां कलिरभूत् भूयांस्तदर्थे उपह्योस् सौहृदं ममानुरूपो नायं व इति तद्गतश्चेतसां स बहुभ्रिश्चस्ताभिरपारणीयस्तपः श्रियान् अर्घोपरिच्छदेषु गृहेषु नानोपोपनामलाम्बः सरोषु सौगन्धिको काननेषु महार्हो सर्यासनो वस्त्रोभूषण स्नानानु लेपाभ्यां मुनिः प्रवेशितः खत्ता
कन्यांतः पुरो रिद्धिमत् ब्रीतः स राजन्याभिरेकः पञ्चाशतावरः तासां कोलिरभूत् भूयांस्तदर्थे अप्पोह्य सौहृदं ममानुरूपो नायं ब इति तद्गतचेतसां स बहुभ्रिश्च स्ताभिरपारो नियस्तपः स्त्रियानो अर्घोपरिच्छदेषु गृहेषु नानोपो बनानम् अमलाम्बोसरसु सौगन्धिको काननेषु महार्हो शर्यासनो वस्त्रोभूषणो स्नानानु लेपे लेपाभ्यो बहारो माल्लकै सालंकृतो स्त्री पुरुषेषु नित्यदारे मे अनुगायत् दिजो भृंगो बंदीषु यद्गार्हस्तन्तु संवीक्षो सप्तदीपो वतीपतिः विस्मितः स्तम्भ्यम् अजहात् सार्वभौमम् सार्वभौम श्रियान्वितं जद्गार्हस्तन्तु संवीक्षो सप्तदीपो वतीपतिः विस्मितः स्तम्भ्यम् अजहात् सार्वभौम श्रियान्वितं एवं गृहेषु अभिरतो विषयानो विविधै सुखै सेवमानो न चातुष्यत् आज्यस्तौकै रीव अनलः एवं गृहेषु अभिरतो विषयानो विविधै सुखै सेवमानो न चातुष्यद् आज्यस्तौकै रीव अनलः स कदाचित् उपासीनो स कदाचित् उपासीनो आत्मापहन्यवात्मनः स कदाचित् उपासीनो आत्मा अपोहन्नव आत्मनः ददर्शो बहुभ्रिश्चाचार्यो मीनो संगो समुत्थितम् अहो इमं पश्यतो मे विनाशं तपस्विनः सच्चरित्रवतस्य अहो इमं पश्यतो मे विनाशं तपस्विनः सच्चरित्रवतस्य अन्तर्जले बारीचरो प्रसंगात् प्रच्छावितं ब्रह्मोचिरं धृतं यत् एवं गृहेषु अविरतो विषयानो विविधै सुखै सेवमानो न चातुष्यद् आज्यस्तौकै रीवानलः स कदाचित् उपासीनो आत्मापोहन्योऽवोमात्मनः ददर्शो भवृश्चाचार्यो मेनो सङ्गसमुत्थितम् अहो इमं पश्यतो मे विनाशं तपस्विनः सच्चरित्रोपतस्य अहो इमं पश्यतो मे विनाशं तपस्विनः सच्चरितव्रतस्य अन्तर्जले बारीचर प्रसंगात् प्रच्छावितं ब्रह्मचिरं धृतं यत् संज्ञं त्यजेत् मिथुनव्रतीनां मुमुक्षुः सर्वात्मना न विसृज्येत् हरिरिन्द्रियाणि अहो इमं पश्यतु मे विनाशं तपस्विनः सच्चरितव्रतस्य अन्तर्जले बारीचरो प्रसंगात् प्रच्छावितं ब्रह्म चिरं धृतं यत् संज्ञं त्यजेत् मृथुनवतीनां मुमुक्षुः सर्वात्मना न विसृज्येत् बहिरिन्द्रियाणि एकश्चरन् रहसि चित्यम् अनन्त ईशे जुञ्जीतो तत् व्रतीषु साधुषु चेत्प्रसङ्गः एकः तपस्वी अहं तथा अम्बसि मत्सो संज्ञात् पञ्चाशत् आसम उतो पञ्चसहस्रसर्गः नान्तं ब्रजामि उभयो
कृत्तो मनोरथानं माया गुणैर हृतो मतिर विषये अर्थभावः एवं वसन् गृहे कालं विरक्तो न्यासमस्थितः वनं वनं जगामम अनु वनं जगामानु जजुस्तत्पत्न्यः पतिदेवतः तत्रो तप्त्या तपस्तीव्रम आत्मोदर्शनमात्मवित् सहैवाग्निभिरात्मानं जुजोजो परमात्मनि त्वा स पत्तूर महाराजो निरीक्षाध्यात्तिकिंगतिम् अन्वीयुस्तत्प्रभवेन शान्त्यम् अग्निमिवार्चिसः इति श्रीमद्भागवत महापुराण परमहंस संहितायां वैयासिक्यां नवमस्कन्धे सौवर्यी उपाख्यानं नाम षष्ठोऽध्यायः समाप्तः। अथो श्रीमद्भागवत महापुराण परमहंस संहितायां वैयासिक्यां नवमस्कन्धे सप्तमोऽध्यायः प्रारम्भः। शिशुक उवाच मान्धातुः पुत्रो प्रबलो जो अम्बोरीशः प्रकीर्तितः पितामहेन प्रवृतो यौवनाश्यस्तु तत्सुतः हरितहस्तस्य पुत्रो अभूत् मान्धात्री प्रबुढा इमे नर्मदा भातृभिर्दत्त्या कुरुकुत्सायो जो उरगै तया रसातलं नीतो भुजगेन्द्रो प्रयुक्तया गान्धर्व्यानवधित्तत्रो व्याधानो वै विष्णुशक्तिधिक् नागात् नागात्लब्धपरं नागात्लब्धपरं सर्पात् अभयं स्मरतादीदं त्रषद्दस्युः त्रषद्दस्युः पौरोकुत्सो जो अरण्यस्य देहकृत् हरियाशस्तस्मा प्रारुनो अथो त्रिवंदन तस्ो सत्व्रत पुत्रो त्रिशंकुरी विश्रुतः प्राप्तश्चंडालता सापत् गुरो कौशिकतेयसा सशरीरगत स्वर्ग अद्यापि दिवि दृश्यते पातितो अर्वागशिरा देवैस्तेनैव स्तम्भितो बलात् त्रयशङ्कवो हरिश्चन्द्रो विश्वामित्रो वसिष्ठयोः तन्निमित्तम् अभुद्युध्यं पक्षिणोर्बहुवार्षिकं सो अनपत्तो विषण्यात्मा नारदस्य उपदेशतः वरूणं शरणं यातो पुत्रो मे जायतां प्रभु यदि वीरो महाराजो तेनैव त्वं जजे इति तथेति वरुणेश्याश्च पुत्रो यातस्तु रोहितः यातो सुतो हि अनेन अङ्गो मां जजस्व इति सववृत् तदा पशुर्निर्देशः शाद अथो मेद्धो भवेदिति निर्देशे च स आगतो जयस्व इति आहो सववृत् दन्त्यः पशुर्जज्जायेरन् अथो मेद्धो भवेदिति दन्तायाता जजस्य इति स प्रत्याहातो सववृत् जदा पतन्ति अश्वदन्ता अथो मेद्धो भवेदिति पशोर्निपोतिता दन्त्या जजस्य इति आहु सववृत् जदा पशुः पुनर्दन्त्या जायन्ते अथो पशुः शुचिः पुनर्याता जजस्य इति स प्रत्याहतो सववृत् शान्नाहिको जदा राजन्यो अथा पशु शुचिः इति पुत्रानुरागेण स्नेहो यन्द्रितचेतसा कालं वञ्चयता तं तमुक्तो देवः स्तमक्षत रहितोस्तदभिज्ञायो पितुः कर्म चिकीर्षितं प्राणो प्रेप्सुर्धनुष्प
धनुषंप्यारी रिहण्यम प्रत्यपद्धतो रोहितहस्तत अभिज्ञायो पीतुः कर्म चिकीर्षित चिकीर्षितम प्राणो पेप्सुर धनुष्पाने अरण्यम प्रत्यपद्धतो। रोहितः स्तत अभिज्ञायो पीतुः कर्म चिकीर्षितम प्राणो प्रेप्सुर धनुष्पाने अरण्यम प्रत्यपद्धतो। पीतरम वरुणोग्रस्तः श्रुत्या यातम महोदरम रोहितो ग्राममेषायो तम इन्द्रो प्रत्यषेधत। भूमिः पर्यटम पुण्यम तीर्थो क्षेत्रो निषेवणे रोहितायादिशत्शक्रु सोऽपि अरण्ये अवशत्समाम् एवं द्वितीये तृतीये चतुर्थे पंचमे तथा अभ्यत्ताभ्यत्तो स्थवीरो विप्रो भूत्वाहो वृत्वः षष्ठं संवत्सरं तत्रोच्चरित्वा रोहितः पुरीं उपव्रजन् अजिगत्वाद् अक्रीणात् मध्यमं सुतं। षष्ठं संवत्सरं तत्रोच्चरित्वा रोहितः पुरीं उपव्रजन् अजिगर्तात् अक्रीणात् मध्यमं सुतं। शुनोसेफं पशुं पित्रे प्रदायो समवन्दत। ततः पुरुषो मेधेन हरिश्चंद्रो महायशः मुक्तो उदरो अजयत देवानो वरुणादीनो महत्कतः। विश्वामित्रो अभवत् तस्मिन् होता चाधुरीरात्मवान् जमदग्नि अहोत् ब्रह्मा वशिष्ठो अयस्यो शामगः। तस्मै तुष्टो ददौ इन्द्रो शातो कुम्भमयं रथं सुनोसेफस्यो महत्त्वम् उपरिष्टात् प्रवक्षते। सत्यं सारं धृति दृष्ट्वा स्वभार्यस्सु सभूपते विश्वामित्रो भिषं प्रीतो ददौ अविहतां गतिं। मनः पृथिव्यां तम् अद्भिस्तेयोसापो अनिलेन तत् खे वायुं धारयंस्तच्च भूतादौ त्वं महात्मनि। मनः पृथिव्यां तावद्भिस्तेयसापो अनिलेन तत् खे वायुं धारयंस्तच्च भूतादौ त्वं महात्मनि। तस्मिन् ज्ञानकलं धत्या मनः पृथिव्यां तावद्भिस्तेयसापो अनिलेन तत् खे वायुं धारयंस्तच्च भूतादौ तत् महात्मनि। तस्मिन् ज्ञानकलं धत्या तया ज्ञानं विनिर्दहन् हित्वा तं सेनो भावेन निर्वाणसुखो संविदा अनिर्देशाप्रतर्केण तस्तु विद्धस्तवन्दनः। इति श्रीमद्भागवत महापुराण परमहंससंहितायां वैयासिक्यां नवमस्कन्दे हरिश्चन्द्र उपाख्यानं नाम सप्तमोऽध्यायः समाप्तः। अथो श्रीमद्भागवत महापुराण परमहंससंहितायां वैयासिक्यां नवमस्कन्दे अष्टमोऽध्यायः प्रारम्भः। शिशु उवाच हरितो रोहितो सुतश्चम्पः तस्माद् विनिर्मिता चम्प्यापुरी सुदेवो अतो विजयो जस्सोचात्मजः। भरूकःस्तत्सूतः तस्माद् वृकःस्तस्यापि बाहुकः। सो अरिभिर्हृतोभु राजा सभार्यो वनमाविशत्। वृद्धं त्वं पञ्चतां प्राप्तं महिष्यनु मरिष्यति ऊर्वेण जानतात्मनं प्रजावन्तं निवारिता। आज्ञायास्वै शपत्नीभिर्गरु दत्तो अन्धशासहो
सहो तेनैव संज्ञातः स गराख्यो महायशः आज्ञायास्वै सपत्निभिर् गरो दत्त अंधसा सहो सहो तेनैव संज्ञातः स गरा सगराक्षो महायशः सगरश्चक्रो वर्ति आसीत् सगरश्चक्रो वर्त्यासीत् सागरो यत्सुतः कृतः यस्तालो जंघ्यानो जवनानो सकानो हैहाय बर्बरानो नावधित गुरुवाक्येन चक्रे विकृतवेशिनः मुंडानो शुश्रुधरानो कांश्चित मुक्तो केशार्धो मुंडितानो अंतर्वासस कांश्चित बहिर्वासो अपरानो सो अशो मेधय रजायत सर्वोदे सर्वभेदो सुरात्मकम् ओर्वो उपदिष्टो योगेन ओर्वो उपदिष्टो योगेन ईश्वराम आत्मन आत्मनमेश्वरम हरिम हरिम आत्मनमेश्वरम सो अशो मेधय रजायत स अशो मेधय स अश्वमेधे रजायतो सर्वो वेदो सुरात्मकम् ओर्वोपो दिष्टो योगेन हरिम् आत्मानम् ईश्वरम् तस्योत्सिष्टम् पशुम् यज्ञे जहाराश्यम् पुरन्दरः सुमत्यः स्तनया दीप्तः प्रीतुरादेशकारिणः हयो अन्येषो मानस्ते समस्तान नखनत महिम प्राग उदिच्छाम दिशि अयम ददृशु कपिलांतिके एशो बाजी हरश्चौरो अस्ते निमिलितो लोचनः हन्यताम हन्यताम पापो इति जष्टि सहस्रेणः उदायुदः अभियजु रुन्मीमेशो तदामनिः हन्यताम हन्यताम पापो इति षष्टि सहस्रिणः उदायुधा अभियजुर् निमेशस्तदामुनेन प्राग् उदीच्याम् दिशि हयम् ददृशु कपिलांतिके एषो बाजी हरश्चौर आस्ते न मिलितो लोचनः हन्यताम हन्यताम पापो इति जष्टि सहस्रिणः उदायुधा ओभि जजु रुन्मीश उन्मीशो तदा मुनिः स शरीराग्निना तावद् महेन्द्रो हतचेतसः त्वा महद्व्यतिक्रमोतो भस्मसत् अभवन् क्षणात् न साधुबाधो मुनिकोपो भर्जिता निपेन्द्रपुत्रा इति सत्तधाम्नि कथं तमोरुषो मयं विभावते जगत्पवित्रात्मनि खेरजो भुवः जस्येरिता सांक्षोमयी दिडेह नौर्जया मुमुक्षुस्तरते दुरत्ययं भवार्णवम् मृत्यु पथं विपश्चितः परात्मो भूतस्य कथं पृथग्मतिः सो अञ्जसो इति उक्तः स केशिन्या नृपात्मजः तस्य पुत्रो अंशुमानो नाम पितामह हितेरतः असमञ्जस आत्मनं दर्शयन् असमञ्जसो आत्मानं दर्शयन् असमञ्जसं जातिस्मर जातिस्वरः पुरा संज्ञाद् योगी योगाद् विचालितः आचरन् गर्हितं लोके ज्ञातीनं कर्मविप्रियम् ज्ञातीनां कर्मो विप्रियं सरस्वां क्रीडतु बालान् प्राश्याद् उद्देजयं जनम् एवं वृतः परित्यक्तः पित्रा स्नेहमपह्यवै योगैश्वर्येण बालान् स्थानो दर्शयित्वा ततो जजौ
Ayodhya vasinaha sarvi balokano puro punaragatano drishtva vishismir rajan raja chapi annatapata angshumans chodito ragya tura turagane shane jaju pitribyo pitribyo khyatanu patham bhasmanti dadarshi hayam tatrasin tatrasinam tatrasinam manim bhikshu kapilaksham adhakshayam astoshat samahitamanah pranjolihi pranato mahano angshuman uvacho angshuman uvacho napashyati tvam paramatmano ajano navodhati adyapi samadhi yuktivihi kuto aparetasyo manah sariro dhir visargo srishta vayamo prakashah saṁsumāna vāja napashyati tvam paramatmano ajano navodhati adyapi samadhi yuktivihi kuto aparetasyo manah sariro dhir visargo srishta vayamo prakashah je deho bhaja stri guno padana gunano viprashvanti uto vatamasya janmayaya mohitos chetah shastam vidu sva sanstham na bahi prakashah tvam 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 aham jnano ghanam prabhavo so prabhavo pradhasto maya guno bhedo mohi tvam tvam tamaho jnano ghanam svabhavo pradhasto maya guno bhedo mohi angshumanu vacho na pashyati tvam paramo atmano ajano na buddhati adyapi samadhi yuktivihi kuta aparetasya manaha sariradhi visarga sishtra vayama prakashaha je devu vaja stri guna pradhana gunano vipashyanti utova tamascha janmayaya mahitos chetasastvam viduhu sa sangstvam sangstvam na bahi prakashaha tvam tvam aham jnano ghanam svabhavo pradhasto maya guna bheda mohai sanandan sananda nadvair munivir vibhavyam katham vimudo paribhavayami prashanto maya guna karmo lingyam anamarupam yad yad asad vimuktak vimukt jad asat vimuktam prashanta maya guna karmo lingyam anamarupam sadasat vimuktam jnanopodeshayo grihito deham namamahe tvam purusham puranam tvam maya rachite loke vastu buddhya grihadishu bhramanti kamo lobhe lobhersha moho vibhranta chetasa addo na sarvabhuta atmana kamo karmendriyasayah moho paso dirochinno bhagavan stavo darshanat sisukubacho itvam gitanu bhavastvam bhagavan kapilo munihi kangshu mantu ubachedam anugrahyo anugrahyo dhyani posisubacho ityam gitanu bhavastvam bhagavan kapilo munihi angshu mantu ubachedam anugrahyo dhyani posi bhagavan vacho aso ayam niyatam vatso pitamaha posustava si bhagavan vacho aso ayam niyatam vatsu pitamaho pashustavo ime cha pitaru dagdhya gangambu arhashine tarat tvam parikram sirasa prashaddu hayomanayat sagara astina pasuna yoggo sesham samapayat
rajyam angshumati rajyam angshumati nasho nispriho muktabandhano urbopo dishto margeno leve gatim manuttamam iti smad bhagavati mahapura paramahansa sangitayam vyasikyam navamaskandi sagarupakhyan ashtom udayah samaptah अतो श्रीमद् भागवत जी महापुरे परमहंस संहितायां वैयासिकचम नवम स्कंदे नवम अध्याय प्रारंभ शिशुवाचो अंशुमांश्च तपहस्तेपि गंगा नयन कामया कालम महांत्यम नाशकन ततो कालेन संस्थितः दिलीपहस्तत्सुतः तद्वद् अशक्तो कालो कालो मेहिबानो भगीरथहस्तस्योषितस्तेपिश सुमहत्तपः श्री सुकुवाचो अंशुमांश्च तपहस्तेपि गंगा नयन कामया कालम महांतम नाशकनत् ततः कालेन संस्थितः दिलीपहस्तत्सुतस्तद्वद् अशक्तः कालो मेहिबान् भगीरथहस्तस्योषितस्तेपि सुमहत्तपः दर्शयामासो त्वं देवी प्रसन्ना वरदास्मिते इत्युक्तः सम अभिप्रायं ससंसावनतु निपः को ओपि धारयति वेगं पतन्त्या मे महीतले अन्नथा भूतलं भित्वा निपूज्यासि रसातलं किञ्चाहं न भूयं जासि नरा मर्जाम मृज्यन्ति अघम मृजामि तदघम काहम राजंस्तत्रो विचिन्तताम से भगीरथ वाचो साधो न्यासीनः संथा ब्रह्मिष्ठा लोकपावनः हरन्ति अघम ते अंगो संज्ञात तेषु अस्ति अगवित हरि तेषु अस्ति हि अगवित हरिः साधवो न्यासीनः शान्ता ब्रह्मिष्ठा लोकपावनः हरन्ति अघम् ते अङ्गसंज्ञात् तेषु अस्ति हि अगवित हरिः धारयिष्यति ते वेगं रुद्रस्त्वात्मा शरीरिणां यस्मिन्नोतोमिदं जस्मिन् ओतोमिदं प्रोतं विश्वं साटीबो तन्तुषु इत्युक्त्वा शौनेपो देवं तपसा अतोषयत् शिवं कालेन अल्पीयसा राजं तस्योपो तस्येषोश्चाशोस्तुष अशोतुष्यत इत्युक्त्वा स निपो देवं तपसा अतोषयत् शिवं कालेन अल्पीयसा राजं तस्येषश्च अशोतुष्यत तथेति राज्ञाभिहितं सर्वलोकहितः शिवः दधारवोहित गंग्यां पादपूतजलां हरेः तथेति राज्ञाभिहितं सर्वलोकहितः शिवः दधारवोहितो गंग्यां पादपूतो जलां हरेः भगीरथः स राजर्षिर्निन्ने भुवनोपावनम् यत्रोषपित्रेणां देहा भस्मीभूतः स्म सेरते रथेन वायुवेगेन प्रयान्तं मनुधावति देशानुपनन्ति निर्दग्धानासिञ्चत् सगरात्मजानो जलस्पर्शमात्रेण ब्रह्मोदण्डो हता अपि सागरात्मजा दिव्यं सागरात्मजा दिवं जगमुः केवलं देहो भस्मभि जज्जलोस्पर्शमात्रेण ब्रह्मोदण्डो हतायपि सागरात्मजा दिवं जगमुः केवलं देहो भस्मभि भस्मीभूताङ्गो संगेन शर्यातः सागरात्मजः किं पुनः श्रद्धया देवीं सेवन्ते ये धृतव्रतः न हि एतत् परमाश्चर्यं सर्वधन्या यदि होदितं अनन्तश्चरणाम्भोजो प्रसूतया भवच्छिदः सन्निवेश्यो मनु यस्मिन् श्रद्धया मुनयो अमलः त्रैगुण्यो दुस्तायं हित्वा शद्दो यातः तदात्मतां
श्रुतो भगी रथाज्ञे श्रुतो भगी रथाज्ञे तस्यो नाभो अपरो अभवत् सिंधु दीपः स्ततोस्तस्माद् अजूतायु स्ततो अभवत् ऋतुपर्णो नलो सखो जो अश्व विद्यामयात् नलत् ऋतुपर्णो नलो सखो जो अश्व विद्याम विद्यामयात् नलत् दत्याख्यो दत्याख्यो हृदयं चास्मै सर्वो कामस्तु तत्सुतः ततो शूदासः स्तत्पुत्रो दमयन्ती पतिर्निपः आहुर्मित्रश मित्र सहम जं वै कलमसाग्नि मुतो कचित् वशिष्ठो शापाद्रक्षो अभूवन अपत्तो सकर्मणा श्रीरजुवाच किं निमित्तो गुरोः शापः सौदासस्य महात्मनः एतद् विदितुमिच्छामः कथ्यतां न रहो यदि शिशुवाच सौदासो मृगयां किञ्चिच्चरन् रक्षो जगानः मुमोचो भातरं सो अथो गतः प्रतिचिकीर्षया संचिन्तयन् अघं राज्ञः शूदरूपो धरो गृहे संचिन्तयन् अघं राज्ञः शूदो रूपो धरो गृहे गुरवे भक्तु कामायु पक्ता निन्ने नरामिषं परिवेक्षमानं भगवानु विलक्षा भक्षो मञ्जसा राजानु अशपत् क्रुद्धो रक्षो हि एवं भविष्यसि भविष्यसि रक्षो कृतं तद् विदित्वा चक्रे दादोशो वार्षिकं सोपि सोपि अपो अंजलि मादायो गुरुं सप्तम समुद्दतः बारितो मदयन्तापो रुषोतिः पादयोर्जहु दिशं खम अवनिं सर्वं पश्यन् जीवोमयं निपः राक्षसं भावापन्यः पादे कलमाशतं गतः व्यापायकाले ददृशे बनूको दंपति दिजौ क्षुधार्थो जगृहे विप्रं तत्पत्न्या आहा अकृतार्थवत् न भवानो रक्षसो साक्षात् इक्षाकूनां महारथः दमयन्ता पतिर्वीरो नाधर्मं कर्तुमर्हसि देही मे अपत्तो कामया अकृतार्थं पतिं द्विजं देहो अयं मनुषो राजन् पुरुषाशाखीलार्थद तस्माद् अश्वो बधो वीरो सर्वार्था बधो उच्यते देहो अयम् मानुषो राजन् पुरुषार्थस्याखिलार्थद तस्माद् अश्वो बधो वीरो सर्वार्थो बध उच्यते एषो हि ब्राह्मणो विद्यांस्तपोशीलगुणान्वितः आरि राधयीशुर् आरि राध आरिराधयीशूर् ब्रह्म महापुरुषः संगीतं सर्वभूतात्मभावेन भूतेषु अन्तर्हितं गुणैः सो अयं ब्रह्मर्षि वर्यस्ते राजर्षि प्रवराद् विभो कथम् अर्हति धर्मज्ञो बधं पीतुरिवात्मजः कर्मणा मनसा वाचा सर्वभूतेषु सौहृदं विद्या विवेको सम्पन्नः शीलम् एतद् विदुर्बुधः तस्यो साधु रपापस्य भ्रूणस्य ब्रह्मवादिनः कथं बधं यथा ब्रह्मोर्मन्नते सन्मतो भवान् यदि अयं क्रियते भक्षस्तर्हि मां खादो पूर्वतः जीविष्ये विनाजेन खनञ्च मृतकं यथा एवं करुणो भाषिण्या विलोपन्त्या अनाथवत् व्याघ्रः पशुमिवा अखादत् सौदासः शापो मोहितः ब्राह्मणि भिक्षो दिधिषु पुरुषादेन भक्षितं सचन्त्यात्मनम् उर्वीम् अशपत् कुपिता सती यस्मात् मे भक्षितो पापो
कामार्ता यहा पतिस्तया तथा तौ अपि तौ अपि मृत्यु राधा मत्तु आराधनाद अकृतपक्वदर्शितः जस्मात् मे भक्षितः पापो कामार्ता यहा पतिस्तया तौ अपि मृत्यु राधानाद कृतोप्रज्ञो दर्शितः जस्मात् मे भक्षितः पापो कामार्ता यहा पतिस्तया तौ अपि मृत्यु राधानाद अकृतप्रज्ञो दर्शितः एवं मित्रोऽसहं स्वप्ता पतिलोकपरायण तदस्तीनि समिध्यग्नौ प्राशो भर्तुर्गतिं गता विशापो द्वादशाब्दान्ते मिथुनाय समुद्धतः विज्ञापो ब्रह्मणि शापं महिषाश निवारितः अतो ऊर्ध्वं तत्त्याजो स्त्रीशूकं कर्मणा अप्रजः वसिष्ठस्तदनुज्ञातो दमयन्त्यां प्रजाम् अधात् सा वै सप्तोषमा गर्भम् अविभ्रन् व्यजायतो जग्ने अश्मनो उदरं तस्याः सो अश्मो शोकस्तेन कथ्यते अश्मोकात् बालिको यज्ञे यः स्त्रीभिः परिरक्षितः नारी कवच इत्युक्तो निक्षत्रे मूलोको अभवत् ततो दशोरथस्तस्मात् पुत्रो ईडो बीडिस्ततः राजा विश्वोशः जस्यो खट्याङ्गश्चक्रवर्ती अभूत् जो देवै अर्थितो दैत्यान अवदित् जुधि दुर्जयोः मुहूर्तम् आयुर्ज्ञातेत्तो स्वपुरं सन्दधि मनः न मे ब्रह्मकुलात् प्राणः कूलो दैवात्म चात्मजः न श्रियो न महि राज्यं न दाराश्चाति वल्लभः न चाल्पे अपि मोतिर्मह्यो मह्यम् अधर्मे रमते क्वचित् न चाल्पे अपि मतिर्मह्यम् अधर्मे रमते क्वचित् नापश्यम् उत्तमश्लोकाद् अन्यत् किंचनो वस्तु अहम् देवै कामो वरो दत्तो मह्यं त्रिभुवनेश्वरै न वृणीत्वम् अहम् कामं भूतो भावनो भावनः जे विक्षिप्तेन्द्रियो धियो देवास्ते सहृदि स्थितं न विदन्ति प्रियं शश्यत् आत्मानं किमुतापरि अथेषो माया रचितेषु संज्ञं गुणेषु गन्धर्वपूरो उपमेषु रूढं प्रकृत्वात्मनि विश्वकर्तुर्भावेन हित्वा तमहं प्रपद्ये इति व्यवोषितो बुद्ध्या नारायण गृहीतया हित्वान्नभावम् अज्ञानं ततोऽस्वं भावोमस्थितः यत्तद्ब्रह्मोपरं सूक्ष्मं अशून्यं शून्यो कल्पितम् भगवानो वासुदेवेति ज्वं गृह्णन्ति हि सत्ततः इति श्रीमद्भगवद्गीतायां परमहंससंहितायां वैयासिकं नवमस्कन्धे खट्टाङ्गोचरितं नाम नवमोऽध्यायः समाप्तः अतो श्रीमद्भगवद्गीतायां परमहंससंहितायां वैयासिकं नवमस्कन्धे दशमोऽध्यायः प्रारम्भः श्रीशुक उवाच खट्टाङ्गाद्दीर्घबाहुश्च रघुस्तस्मात् पृथुस्रवः अजहस्ततो महाराजस्तस्माद्दशोरथो अभवत्
तस्यापि भगवानेश साक्षात् ब्रह्मोमयो हरिः अंशांशेन चतुर्धा अगत् पुत्रत्वं प्रार्थितः सुरैः रामो लक्ष्मण भरतो शत्रुघ्नः इति संज्ञया तस्यानुचरितं राजन् ऋषिभिस्तत्त्वदर्शिभिः श्रुतो हि वर्णितं भूरि तया सीतापतेर्मुः गुरुवर्थे त्यक्तो राज्यो व्याचरत अनुबनम पद्मपद्भ्याम प्रियाय पानी स्पर्शाक्षमाभ्याम मृजीतो पथो रुजो जो हरि इंद्रानुजाभ्याम वैरूप्यात् सुपर्णाक्षा प्रियो विरह रुषा रूपीतो भ्रूबिज्जिम्ब त्रस्ताद्री बद्धो हेतु खलो दबो दहनो कौशलेन्द्रो अवत कौशलेन्दो अवतारत्न विश्वामित्राधरे जेनो मारीचाद्या निशाचरः पश्यतु लक्षणस्वैव हदा नैरीतो पुंगवः जो लोको वीरो समा समीतौ जो लोको वीरो समीतौ धनु रश्यम उग्रम सीता स्वयंवर गृहे त्रिशतो उपनीतम अदायो बालो गजो लीलो इवेक्षु यष्टिम सज्जीकृतम निपो विकृष्यो बभंज मध्ये जो लोकवीरो मसितो धनु रश्यम उग्रम सीता स्वयंवर गृहे त्रिशतो उपनीतम आदायो बालो गजलीलो इवेक्षुजष्टिम सज्जीकृतम निपो विकृष्यो विभंजमते जित्वानुरूपगुणशीलो भजन्च रूपां सीताभिधां श्रियं उरस्याभिलब्धमानं मार्गे व्रजन भृगोपतेर्व्यानयत् प्ररूरं दर्पं महिमकृतो यस्त्रीरलाजबीजं जित्वानुरूपो गुणश्रियो वयो अंगरूपां स्थिताभिधां श्रियो मुरस्वाभिलब्धमानं मार्गे व्रजन् भृगुपतेर्व्यानयत् प्ररूरं दर्पं महिमकृतो यस्त्रीरलाजबीजं या सत्यपाशो परिबीतो पितुर्निर्देशं स्त्रैणस्सो चापि शिरसा जगृहे सवर्या भार्यः राज्यं श्रियं प्रणयिनो सुहृदो निवासं त्यक्त्वा जजो वनम् अशुनीब मुक्तसङ्गः रक्षः शशुवशुर्व्याकृतो रूपम् अमशुद्धबुद्धे तस्या खरत्री शीरो दूषनो मुख्य बंधुनो जगने चतुर्दश सहस्रो पारणीय को दंड पानी रटमानो उबासो कृच्छम सीता कथा श्रवण दीपितो हृच्छयेन सृष्टम विलक्ष्य निपति दशकंदरेन जगने अद्भुतैर्नवो पूषा श्रमतो अपकृष्टो मारिचो मासु विशिखेन यथा कमुग्र रक्षो अधमेन वृकोवद विपिने अशमक्ष वैदेहो राजो दुहिते दुहितो दुहितर्यो अपया पितायं रक्षो अधमेन वृकोवद रक्ष अधमेन वृकवद विपिने असमक्षं वैदेहो राजो दुहितर्यपया पितायं भ्राता बने कृपणवत् प्रियाया विमुक्तः स्त्रीसंगिनां गतिमिति प्रथयंश्चकार
dagdhyatmakritva hatakritto mahan kabandham saksham vidayo kapi bhir daita gatim tai buddhyatho vali nihati plavagendra sainair belamagatsa manojo ajabhavar chitangrihi Vishyamitradhari jeno marichadya nisacharaha Pashyato lakshana svaibo hata nairito pungavaha Jo loko biro samitau dhanu raisham ugram Sitasayam varo grihe trishato ponitam Balayo balok gajalilo ibekshu yastim sajjikritam nipo vikrisho babanjamadhe Jitvanurupo guno sul shilo bayo angarupam sita vidham sriyam urasi abhilavadamanam Marge brajan brigapatir banayat praduram Darpam mahim akrito yastri rarajo vijam ya satya paso paribito pitur nir desham strainya sachapi sirasa jagrihe savarya bharya rajam sriyam pranaino sruhido rajam sriyam pranaino sruhido nivasam tektva jaju banam ashuni bo mukta sangha Rakshasasur Vyakrito Rupam Ashuddhavu Dehistashaha Kharotri Shiro Dushano Mukha Bandhuna Jagne Chaturdasa Sahasram Aparaniyako Dandapani Ratamano Ubaso Krishyam Sita Katha Sravano Deepito Hrichayena Srishtam Bilakcho Nripatidasa Kandarena Jagne Adbutaina Bopushasramato Apakrishto Maricho Masu Vishikhena Yathakarmuka Kamograha Rakhyo adhameno brikobat bipine asamaksham vaideho rajo duhitar yapo yati apayapitayam bhatra bani kripanabat priyaya vyoktah stri shanginam gatimiti prathayamschachar Dvagdātmu kritto hato kritto mahan kavandham sakyam Dagdhyatmu kritto hato kritto mahan kavandham sakyam vidhayo kapibhir daita gati ngtai badnatho bali nihati Plavagendro sainair belam agatsa manujo ajo bhavar chitangri jadroso vibramo vikrito katakshapato sangvranto nakramakaro bhayagirna ghosha jadroso vibramo vibritto katakshapato Shambranto makaro nakra makaro bhayo girna ghosha jadaro sho vibramo vibritto katakshapato Shambranto nakra makaro bhayo girna ghosha Sindhu saro sarasi arhanam parigrijjarupi padar bhindam upo gammo babhasa etat Na tvam bayam jaradhiyo nu vidamo bhumano kutastamadipurusham jagatamadhisham yat sattotaha suragana raksha rajasaha yat sattotaha suragana rajasaha prajesha Mannascha bhuta patayuho sa bhavanu gunesha Kyamam prajahi jahi vishas vishabasho avameham Trailakcha ravano
Tailakyaravanam abapnuhi virapatnim kamam prajahi jahi vishasravaso avameham kamam prajahi jahi vishasravo avameham Tailakyaravanam abapnuhi virapatnim Badnihi setumiho badnihi shit setumiho je jasaso bitatair gayanti digbi jaino jam upetto bhupaha ja baddho badno baddho dadhu baddho dadhu baddho dadhu rugupatir bibidadrikutai setum kapindro karakampito bhuruhangai Shugribo nilo hanumat pramukhai ranikair lankyam bibishanad drishab vishad agrodagdham sabanorendro balarudro viharakashto sri daro gopuro raso balobhirvitanka Nirbhijya mano dhishana dhajo hema kundo sringataka gajakuloir hradani bhagurna sabanorendro balarudho viharakashto sridharo gopuro rasodo balovhi bitanka Nirbhijya mano dhishana dhajo hema kumbho Sringataka gajo kuhair radini bhagurna rakshah patihi stadavalakcho nikumbakumbo dhumraksho durmuko surantara narantakadino putram prahastam matikayo vikampanadino sarvanugano samohino datho kumbakarnam Tang jatudhano pritanam asi shula chapo prasastrid sakti saru tomoro kharogodurgam sugribo lakshano maruta sut gandho madanilango darcho panasadi bhi rannito ayat Tang jatudhano pritanam asi sulo chapo prastir shakti sarutomaro kharagodurgam sugriva lakshano maruta suta gando madani lango darkshopanasadi virannito ayat te anikapa rugupate ravi patta sarve dandyam varutho mibho patti rathasho yodhoi jagnu jagnadrumai jagnurdrumair gidi godeshu bhirangadadyaha sita vimarsho hato mangalo ravane shano Rakshapatihi shabbalo, Rakshapatihi shabbalo, nasti, Rakshapatihi shabbalo, nasti, mavikshurushto, arujo, janakam matabhi, sasar ramam, shasandana, swasanandi, dumoti, matolino, Uponite vibhrajamanam ahanad nishitai khuraprai Ramah stam ahu purushad purisho Ramah stam ahu purushad apurisho janya kanta samaksho samaksham shatapo hrita swabatte takto Takto trapatrasho, takto trapasho, phalam addo jugupsitasho, jachami kalo ibo kortur alangavirjaho, evam nikopan dhanasi sanditam mutsasarjo banam, sa bhajramibo tad hridayam bibhedo, so astrik bamano, daso mukhair napatat
विमानाद हाहेति जलपति जने सुकृति वो रिक्ता ततो निष्क्रम लंकाया जातु धन्य सहस्रशः मंदोदर्या समं तत्रो परुदंतो उपाद्रवन सानो सानो बंधुनो परिसज्जो लक्षणेनाशुभिरर्दितानो रुरुदुहु सुस्वरं दीना ग्रंतो आत्मानं आत्मना हा हतास्म वयं नाथो हा हतास्म वयं नाथो लोको रावण रावण कंग कंग जायच्छरणं लंका त्वद्विहीना परार्दिता न वै वेदो महाभागो न वै वेदो महाभागो भवानो कामो वशं गतो तेजो अनुभावं सितया जेनो नीतो दशामिमां कृत्वैषा विदभा लंक्या भयं च कुलनन्दन देहो कृतो अन्यं गृध्यान्याम आत्मा गृध्यान्या आत्मा नरको हेतवि शिशुकुवाचो स्वानं भीषण शिशुकुवाचो स्वानं विभीषण चक्रे कौशलेन्द्रानुमोदितः पितृमेभिधानेन जुक् जदुक्तं संपरायिकं ततो ददर्शो भगवान अशोको अशोको वनिकाश्रमे क्षामं स विरह व्याधिं शिशं शपामूलमाश्रितां रामः प्रियोतमां भार्यां दीनां भिक्षान्नुकम्पतो आत्मो दर्शनाल्लादो विकसद मुखो पंकजां आरोप्य आरुरुहे जानं भातृभ्यानं हनुमोदयतो विभीषणाय भगवान् दत्त्या रक्षो गणेशतां लंक्यामायुश्च कल्प्यान्तं जजौ चीर्णो व्रतः पुरीं अवकीर्यमानः कुसुमैर्लोकपालार्पितैर्पथि उपगीयमानचरितः शतधृत्वादिभिर्मुदा गोमूत्रो यावकं श्रुत्या भातरं बल्कलाम्बरं महाकारुणिको अतपज्जटिलं स्तण्डिलेशयम् भरतः प्राप्तम् आकर्णो भरतः प्राप्तम् आकर्णो पौरमात्तो पुरोहितोई पादुके शिरसि न्यासो रामं प्रत्युद्दत्वाग्रजं नन्दिग्रामात् स शिविरात् गीतमादित्रो निशनै ब्रह्मघोषेण च मुहुः पठद्भिर्ब्रह्मवादिभिः शरणो कक्षो पताकाभिर्हैमैश्चित्रोद्धजैरथै सदस्यैरुक्मो सन्याभै सन्याहैर्भटैर्पुरटोवर्मभि शरणो कक्षो पताकाभिर्हैमैश्चित्रोद्धजैरथै सदस्यैरुक्मो सन्याहैर् भटोईर पुरटो बर्मभी श्रेणी भीर बारु मुख्या भीर भृत्वैश्चैवो पदानुगोय पारो मिष्ठानुपादायो पन्यानि उच्चावचानि च पादयोर नपतत प्रेमना विक्लिन्नो हृदये क्षण पादुके नस्तु पुरतः प्राञ्जोलिर बाष्पलोचनः तमाश्लिष्यो चिरं दभ्यां स्नापयत नेत्रो जय जलय रामो लक्षण सीताभ्याम विप्रेभ्यो जे अर्ह सत्तमा तेभ्यो स्वयं नमश्चक्रे प्रजाभिश्च नमस्कृतः धुन्यन्त उत्तरासनां संज्ञान धुन्यन्त उत्तरासनां पतिं भिक्षो चिरागतम उत्तरः कौशलामाल्लयि किरन्तो नन्नृतूर्मुदा पादुके भरतो अग्रिण्यात् चामरो व्यजनोत्तमे विभीषणः सुग्रीवः श्वेतच्छत्रं मरुत्सुतः धनुर्निशङ्ग्यात्
धनुर निशंग्यात छत्रज्ञ सीता तीर्थो कमंडलम अभिव्रद अभिव्रद अभिव्र अभिव्रद अंगदम खरगो हैमं चर्मो चर्मर्ख्यो चर्मर्ख्यो राननिपो पुष्पकस्थो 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 नुतः स्त्रीभिः स्तुयमानश्च बन्दिभिः विरेज भगवान् राजन् ग्रहैश्चन्द्रो इव उदितः भ्राताभिनन्दितः भ्राताभिनन्दितः सो अथो सोत्सवां प्राविशत्पुरीं प्रविश्यो राजभवनं गुरुपत्नी स्वमातरं गुरुनु वयस्वावरजान पूजितः प्रत्यपूजयत् वैदेही लक्षणश्चैव तथावत् समुपेयतुः पुत्रानो स्वमातरः स्तास्तु प्राणं स्तन्यो इवोत्थितः आरोप्यांके भी सिंचन सिंचन्तु बाष्पौघैर्बीजौ शुचः जटा निर्मुच्चो विधिवत् कुलवृद्धै समं गुरुः अवसिंचाद् यथैवेन्द्रं चतुः सिन्धुजलादिभिः एवं कृतो शिरोस्नानः सुवासः स्वग्वलङ्कृतः स्वालङ्कृतै सुवासोभिर्भातृभिर्भर्जया बभू अग्रहीद् आसनं भत्रा प्रणीपत्तु प्रसादितः प्रजाः सधर्मनिरता वर्णाश्रमो गुणान्वितः जुगोपो पितृवत् रामो मेनिरे पितरञ्जतम् तेतायं वर्तमानायं कालः कृतो समोऽभवत् रामे राजनि धर्मज्ञे सर्वभूतो सुखावहे तेतायं वर्तमानायं कालः कृतो समोऽभवत् रामे राजनि धर्मज्ञे सर्वभूतो सुखावहे वनानि नद्यो गिरजो वर्षाणि दीपस्त्रीषन्दवः सर्वे कामोधुगा आसनो प्रजानां भरतर्षभ नाधि व्याधि जराग्लानि दुःखशोको भयक्लमः मृत्युश्चाच्छिनत्वां नाशीत् रामे राजनि अधक्षये एको पत्नी व्रतो धरो राजर्षि चरितः शुचि सधर्मं गृहो मेधियं शिक्षयं स्वयं आचरत् प्रेम्नानुवृत्त्वा शीलेन प्रश्रयावनता सती धिया ह्रिया च भावज्ञा भर्तुः सीता अहरत्मनः इति श्रीमद्भागवजी महाप्रभु परमहंस संहितायां वैयासिक्यां नवमस्कन्दे श्रीरामचरिते दशमोऽध्यायः समाप्तः।